ॐ श्री परमात्मने नमः। अथ द्वादशोऽध्यायः। भक्तियोगः। अर्जुन उवाच एवं शतचतुष्टाये भक्तसङ्कल्पुपासते शेषकक्ष्यानमो व्यक्तं शेषाङ्के योगवित्तमः। श्रीभगवानुवाच मय्यवेश्य मनो ते मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मतः ते तु क्षरमनिर्देश्यं मव्यं सङ्कल्पुपासते सर्वत्र मचिन्तनं कूटस्थमं चरं ध्रुवं तन्नियमेन्द्रियग्रामं सर्वत्र मबुद्धय ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः प्रयतोऽधिका करोते कामव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते चेतु सर्वाणि कर्माणि मोहितन्यासमत्परा अनन्येनैव योगेन मां ध्यायन्ता उपासते ते समूढता मृत्युसंसारसागरात् भवामि नाचिरपार्थं मय्यवेशितचेतसाम् मय्यवमानाधत्स्व मयि बुद्धिं निवेशय निबध्निष्यसि मय्येव अत ऊर्ध्वं न संशय अर्थचित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छत्तुं धनञ्जय अभ्यसेत्य समर्थोऽसि मत्कर्म परमो भव मदर्थमापि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अर्थितव्यदसक्तोऽसि कर्तुं मज्जोगमर्चितः सर्वकर्मफलत्याग ततः कुरु यथात्मवान् श्रेयो हि ज्ञानमोऽभ्यासात् ज्ञानध्यानं विशिष्यते ध्यानकर्मफलत्याग त्यागच्छन्ति निरन्तरम् अद्वेष्टा सर्वभूतानां मत्सकरुण एव च निर्ममो निरहङ्कार समदुःखसुखक्षमी सन्तुष्टः सततं योगी यथात्मा दृढनिश्चय मय्यतीतमनर्बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्न द्विजते लोको लोकान् न द्विजते च हर्षमर्थभयवर्गे मुक्तः स मे प्रियम् अनपेक्षा तुष्टिदक्ष उदासीनागतव्यथा सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः जनहृष्यति न द्वेष्टि न शोचति न काङ्क्षति परित्यागी भक्तिमान् च स मे प्रियः समचैत्रे च मित्रे च तथमानापमानयो शीतोष्णसुखदुःखेषु समसङ्गविवर्जिता तुल्यनिन्दास्तुतिर्मौनिं सन्तुष्टः केनचित् हानिकेतस्थिरमति भक्तिमान् मे प्रियो नरो चेतो धर्मामृतमिदं यथन्तं पर्युपासते श्रद्धानामपरत्मा भक्तस्तेऽतीव मे प्रियम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे भक्तियोग नाम द्वादशोऽध्यायः। गीताशास्त्रमिदं पुण्यं च पठेत् स पुमान् विष्णुपदमुवाप्नोति भयशोकविवर्जितं गीताध्यायनस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च माननिर्वाचनं पुंसा जलस्नानं दिने दिने तत्तद्गीतावति स्नानं संसारमरणासनं गीता सुगीता
न बीजते सर्वोपनीततो गावत भागवतानन्दनं पार्थवर्ष सुधीर्भुक्तासु सङ्गीतं वितङ्मम् एकशास्त्र देवकी पुत्र गीतमेकदेव देवकी पुत्र एव एकमन्त्रस्य नामानि च निकर्मार्थकं च देवस्य सेवा